सदास्तिरेरङ्गैष्टवांसनो महिदेव हितं जदायुः। ॐ द्वाजामि ब्रह्मणा वन्दमानस्तदा शास्ति यजमानो हव्रभिः अहेजमानो वरुणे हवोद्युरुसगुं समान आयुः प्रमोगे। सपर्वश्री सर्वतो भद्रमनुदेवताभ्यो नमः। ध्याये ध्यानं समर्पयामि। वामहस्ते अक्षतां गृहीत्वा दक्षिणहस्तेन अर्चयेत। ॐ ब्रह्मज्ञानं प्रथमं पुरस्तादु श्रीमतः सुरुचोपेन आवह सवस्या उपमास्य विष्टाः सदस्यजोनिमसदस्य विवः। ॐ भूर्भुवः स्वः ब्रह्मणे नमः। ब्रह्मां पूजयामि। ॐ वयगुं सोमप्रदेदवमनुष्ठानो व्रतः प्रजावन्तः श्चेमहि। ॐ भूर्भुवः सोमाय नमः। सोमं पूजयामि। ॐ तमेशानञ्जगातसत्पतिन्धियञ्जिन्वमवसे होमये वयं मा भोगानो यथा वेदसामस्मिदिक्षितापारन्तः स्वयं भूर्भुवस्व ईशानमीशानं पूजयामि। ॐ त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे स्वगुं सूरमिन्द्रं मापयामि शुक्रं पुरोहोतमिन्द्रगुषितो मघवाध्यात्मेन्द्रः। ॐ भूर्भुवस्व इन्द्राय नमः। इन्द्रं पूजयामि। ॐ तन्नो अग्निरवदेव पायुर्मघोर्नोरुचतन्वश्च वन्द्यात्रादातोकस्य तन एकवामसिनिमेकगुं वक्षमाणस्तव प्रति। ॐ भूर्भुवस्वाग्ने नमः। अग्निं पूजयामि। ॐ जमाय त्वाङ्गिरस्ते प्रतिमदे स्वाहा स्वाहा घर्माय स्वाहा घर्मः पित्रे। ॐ भूर्भुवस्व हिमाय नमः। हिमं पूजयामि। ॐ सुन्वन्तमजमानमच्युतेन सेत्यां विहितस्य अन्यमसंक्षसातैत्या नमो देवे निरतेभ्यमस्तु। ॐ भूर्भुवस्व नित्यं पूजयामि। ॐ तद्वाजामि ब्रह्मणा वन्दमानस्तदा शास्ति यजमानो हविभिः अहितमानो वरुणे हवोदिरुसगुं समान आयुः प्रमोगेः। ॐ भूर्भुवस्व वरुणाय नमः। वरुणं पूजयामि। ॐ मानो नियुद्भिः स्थितिर्दद्वरगुं सहस्रणेभिरुपयायज्ञं मापायो अस्मिन् सवने सवने मादयसुजं तातुस्तिभिः सदा नः। ॐ भूर्भुवस्व वायवे नमः। वायुं पूजयामि। ॐ पशुभ्यस्वादेवस्वादेवस्वासञ्जानाथान्त्या वा पृथिवीप्रावरुणो त्वाविष्ट्यावनामाभ्यन्दुपयोगगुंरिहाणा मरुतां प्रकरेच्छपशास्निर्भूत्वा देवं चतुर्थो नो वृष्टिमावह चुक्षुप्पा अग्नेशुमे पाहि। ॐ भूर्भुवस्व अष्टदशभ्यो नमः। शुभसुं पूजयामि। ॐ जतो देवानां प्रतिदिशो नामाद्यासो भवता मृडयन्तः आपूर्वाची सुमसुर्त्यादमुहोस्त्या परिभोवितरा सदा। ॐ भूर्भुवस्व द्वादशतेभ्यो नमः। द्वादशतान् पूजयामि। ॐ स्विनादि सक्षुः प्राणेन सरस्वती बीर्जं मा वाचेन्द्रो बलेनेन्द्राय विवेन्द्रियं मा। ॐ भूर्भुवस्व स्विभ्यां नमः। स्नेहकुमाराय नमः पूजयामि। ॐ विश्वे देवास आगत शृणुताम इमगुं हवं मा एतं बर्हि निपीततौपयाम गृहीतोऽसि विश्वैर्स्वादेवीभ्य एकति ज्योतिर्विश्वैर्स्वादेवीभ्यः। ॐ भूर्भुवस्व सपैतृविश्वेभ्यो देवीभ्यो नमः। सपैतृविश्वान् देवान् पूजयामि। ॐ अभित्यन्त्यैव गुं सवितारमण्योः कविकर्तुमर्चामि सवकुमृत्नधाम विप्रियं मतिं कविं मा ऊर्ध्वा समतिर्भा अदितिसवीमनि हिरण्यपाणिरमिनीतसुक्रतुः कृपास्वः प्रजास्त्वा प्रजास्त्वानुप्राणन्तु प्रजास्त्वामनुप्राणिः। ॐ भूर्भुवस्व सतीक्षेभ्यो नमः। सतीक्षान् पूजयामि। ॐ नमो सर्वेभ्यो जे के च पृथिवे मनुजे अन्तरिक्षे च जीवितेभ्यः सर्वेभ्यो नमः। ॐ भूर्भुवस्व अष्टकुलनागेभ्यो नमः। अष्टकुलनागान् पूजयामि। ॐ मृदाकाडदधामा निर्गन्धर्वस्योपदयो सरसो मुदो नामासनयुतं प्रमुक्षितं वाक्मे स्वाहा वार्ताभ्यः ताभ्यः स्वाहा। ॐ भूर्भुवस्व गन्धर्वाप्सरेभ्यो नमः। गन्धर्वाप्सरान् पूजयामि। ॐ जदग्रन्थः प्रथमं जायमान उद्यन् समुद्रादुतवा पुरीघातासे सच्चाहरिणस्य बाहोपस्थिमहिजातं ते अर्वण्ण। ॐ भूर्भुवस्व स्कन्दान् स्कन्दं पूजयामि। ॐ आसुः सुदानो भृगवो न भीमो घनाघनः सोमनश्रीगणे नाम सङ्क्रन्दनो निमिव एव वीरः शतकुंसैना अजयसाकमेन्द्रः। ॐ भूर्भुवस्व वृषभाय नमः। वृषभं पूजयामि। ओंकारगिरसि समुदस्त्वाख्या वर्णयामि समापोद्रिमतसमोखधीभिरोखधीः। ॐ भूर्भुवस्व शूलाय नमः। शूलं पूजयामि। ॐ शुक्रज्योतिश्च ज्योतिश्च ज्योतिगमाश्च शुक्रश्चरितपाश्चातिगुंहाः। ॐ भूर्भुवस्व दक्षादिसप्तगणेभ्यो नमः। दक्षादिसप्तगणान् पूजयामि। ओम अम्बे अम्बिके बालिके नमानयति कश्चनाशुभः सुमृगां काम्बीलवासिनीं ओम भूर्भुवस्वः मातृकादेवीं पूजयामि। ओम इदं विषमशिखरमे त्रेधानदे पदं समूढमसपाकुसुरे स्वाहा। ओम भूर्भुवस्वः विष्णवे नमः विष्णुं पूजयामि। ओम पितृभ्यः सुदायभ्यः सुदा नमः पितामहेभ्यः सुदायभ्यः सुदा नमः प्रपितामहेभ्यः सुदायभ्यः सुदा नमः। क्षन्पितरो मे मदन्तपितरोति त्रिपन्तपितरः पितरः सुमन्तु मम। ओम भूर्भुवस्वः सुधायमः सुधां पूजयामि। ओम परम मृत्यो अनुपरेहि बन्धांश्चो अन्य इतरो देवयानात् चक्षुमदेशुष्पते ते प्रवीमिमानः प्रजापुरीर्भोमोतपीरान्। ओम भूर्भुवस्वः मित्रोगान् पूजयामि। ओम गणानां त्वा गणपतिं हवामहे प्रियाणां त्वा प्रियपतिं हवामहे निधीनां त्वा निधिपतिं हवामहे सोमवाहमजानिगवतमातुमजास्यवतं। ओम भूर्भुवस्वः गणपतिं गणपतिं पूजयामि। ओम अप्सुग्नेशादिष्टवशोखदिरनुरुद्धसे गर्भे संजायसे पुनः। ओम भूर्भुवस्वः दिभ्यो नमः अपः पूजयामि। ओम मरुतोच्चैक्षये पातादिवो विमहसः सुसुगोपातमोजनः। ओम भूर्भुवस्वः मरुद्भ्यो नमः मरुता पूजयामि। ओम सोना पृथिविनो भवान् क्षरारिवेशनिष्ठानः सर्वसप्रथाः। ओम भूर्भुवस्वः पृथिवी नमः पृथिवीं पूजयामि। ओम पञ्चनद्यः सरस्वतीमभियन्ति स्रोतसः सरस्वती तु पञ्चदासो देशे भवसरिता। ओम भूर्भुवस्वः गङ्गानदीभ्यो नमः गङ्गानदीं पूजयामि। ओम समुद्रोऽसि नवस्वानात्रदानः सम्भूर्मयो भूरविमापाय स्वाहा। मारुतोऽसि मरुताङ्गणः सम्भूर्मयो भूरविमापाय स्वाहा। शूरसि दुस्वान् सम्भूर्मयो भूरविमापाय स्वाहा। ओम भूर्भुवस्वः सुतसागरेभ्यो नमः सुतसागरान् पूजयामि। ओम प्रप्रपस्य त्रिपस्य स्थानाश्चरन्ति सुशिचय्यानाः ता आववितन्नधरागुदग्धाहिमनुरीयमाणाः विष्णोत्क्रमणमसि विष्णोत्क्रान्तमसि विष्णोः क्रान्तमसि। ओम भूर्भुवः स्वमेरुं पूजयामि। ओम गणानां त्वा गणपतिं हवामहे प्रियाणां त्वा प्रियपतिं हवामहे निधीनां त्वा निधिपतिं हवामहे वसोमवाहमजानिगर्भदमातुमजाशिर्वदम्। ओम भूर्भुवस्वः गदां पूजयामि। ओम त्रिगुंसधाम विराजति वाक्पतङ्गाय धीयते प्रतिवस्तोरहद्युभिः। ओम भूर्भुवस्वः त्रिशूलाय त्रिशूलं पूजयामि। ओम महानेन्द्रो वज्रहस्तः कोडसे सर्वश्चतुहन्तु पाप्मानञ्जोऽस्मान् द्वेष्टि उपयाम गृहीतोऽसि महेन्द्राय त्वैकतेजो निर्महेन्द्राय त्वा। ओम भूर्भुवः स्वः वज्राय नमः वज्रं पूजयामि। ओम वसुष्ठमे वसुष्ठमे कर्म च मे सतिष्ठमे तिष्ठम एम शमज्या च मे गतिष्ठमे प्रबन्धाम। ओम भूर्भुवः स्वः सत्यं पूजयामि। ओम इड एष रित एहि काम्या एत मयिवः कामधरणं भूयाद। ओम भूर्भुवः दण्डाय दण्डं पूजयामि। ओम खड्गोपे स्वदेवः स्वाकृष्णः कर्णो कृद्धावस्तरुक्षुस्तेर्चसामेन्द्राय सूकरः सुकुंहो मारुतः कलासः विभगासुगुणस्ते स्वरिप्याये स्वेखान् देवानां प्रगतः। ओम भूर्भुवस्वः खड्गाय खड्गं पूजयामि। ओम उदुतमं वरुणपाशं भीमधियमकुश्रधाय अधाभयमादित्यप्रतीतवानागसो अदितये श्याम। ओम भूर्भुवस्वः पाशाय नमः पाशं पूजयामि। ओम कुंसमे मे दाविष्टमे अधिपतिष्टमोपाकुष्टमे प्रजामष्टमे मेत्रावुष्टमे आसमष्टमे प्रतिपस्थानष्टमे सुष्टमे मन्दीचमे जनेन वन्दाम। ओम भूर्भुवस्वः अङ्कुशाय नमः अङ्कुशं पूजयामि। ओम आयं गौः श्रीरमेतसदन्मातरं पुरः पितरं च प्रियं स्वाहा। ओम भूर्भुवस्वः गौतमाय नमः गौतमं पूजयामि। ओम अयं दक्षिणा विश्वकर्मा स्यमनो वैश्वकर्मणं ग्रीष्मो मानस्तुष्टुप्रेग्ने दुष्टुवः स्वारकुस्वारादन्द्रजामोन्द्रजामा पञ्चदशः पञ्चदशा बृहद्भरद्वाजर्गृहे प्रजापतिगृहे त्वया त्वया मनो गृह्णामि प्रजाभ्यः। ओम भूर्भुवः स्वः भारद्वाजाय नमः भारद्वाजं पूजयामि। ओम इदमुत्तराशस्य श्रोत्रगुं सौवगुं सरश्रोत्र्यनुष्टुप्साद्यनुष्टुप एदमेडान् मन्धे न एकविगुं साद्वेराजं विश्वामित्रर्गृहे प्रजापतिगृहे त्वया त्वया श्रोत्रं गृह्णामि प्रजाभ्यः। ओम भूर्भुवः स्वः विश्वामित्राय नमः विश्वामित्रं पूजयामि। ओम त्र्यायुगं च मदने एकस्य माजदेवे रुद्रायुगं दण्डोऽस्त्रायुगं। ओम भूर्भुवः स्वः कश्यपाय नमः कश्यपं पूजयामि। ओम अयं पश्चात्स्तुभ्य स्वभ्य च संवरेकाश्चाच्यो जगदेवारिभि जगत्या समाजकुरः सुरास्तदसः सतदसाद्वैरूपं जमदग्निर्गेः प्रजापतिगृहीतया त्वया गृह्णामि प्रजाभ्यः। ओम भूर्भुवस्वः जमदग्निं पूजयामि। ओम अयं पुरो भुवस्य प्राणो भौवायनो वसन्तः प्राणायनो गायत्री वासन्ती गायत्री गायत्रं गायत्रादुपाकुशूरोपा कुशोऽस्ति वृत्तिवृत्तो रथन्तरन् वसर्गेः प्रजापतिगृहीतया त्वया प्राणं गृह्णामि प्रजाभ्यः। ओम भूर्भुवस्वः वसिष्ठाय वसिष्ठं पूजयामि। ओम अत्र पितरो मातयध्वं यथा भागमावृखायध्वं मा अमीमदन्त पितरो यथा भागमावृखायिखत। ओम भूर्भुवस्वः त्रिं पूजयामि। ओम तं पत्नीभिरनुगच्छेम देवाः पुत्रैर्भ्रातृभिरुतवा भ्रातृभिरुतवा हिरण्यैः नाकं घृणानाः सुकृतस्य लोके तृतीये पृष्ठे अधिरोचने दिवः। ओम भूर्भुवस्वः अरुन्धतीं पूजयामि। ओम अदितेरास्नासेन्द्राण्यामुष्णीवः पूखासि घर्माय दीक्व। ओम भूर्भुवस्वः इन्द्रिं पूजयामि। ओम अम्बे अम्बिकें बालिके न मानयति कश्चन स्वस्तिसुखः सुन्द्रिकां कान्तैर्वासिनीं ओम कौमारीं कौमारीं पूजयामि। ओम इन्द्राय युधियोगितोत्प्रचोदः सुतावतः उपब्रह्माणि पाकहतः। ओम भूर्भुवस्वः ब्राह्मीं पूजयामि। ओम इन्द्रस्य क्रोडोदित्ये पाच्यन्ति शास्त्रबोधित्ये वसजीमोतान् हृदयोपसेनान्तरिक्षं पुरी तथा नव उदृजेन चक्रवाको मत्स्नाभ्यां देवं मृगाभ्यां वीरिं पलाशिभिरुपलां क्रीन्हा उन्मेकाङ्ग्लोमविग्लो विगुल्माहिराभिः स्रवन्तीरहिताङ्गचुभ्यां समुद्रमुदरेण वैश्वानरं स्मना। ओम भूर्भुवस्वः वारायणं पूजयामि। ओम अम्बे अम्बिकें बालिके न मानयति कश्चन षष्ठसुखः सुभद्रिकां कां वीरवासिनीं ओम भूर्भुवस्वः चामुण्डाय नमः चामुण्डं पूजयामि। ओम आप्यायस्व समेतु ते विश्वतः सोमपृष्ण्यं मा भवापास्य सङ्गते। ओम भूर्भुवस्वः वैष्णवीं पूजयामि। ओम जातिर्दृशिवादनोरघोरा पापकासनेतयानुसन्वासन्तमयाग्रे सन्ताभिषागसेः। ओम भूर्भुवस्वः माहेश्वरीं पूजयामि। ओम समखेति व्याधिया संदक्षिणयोरुक्षा माम आयुः प्रमुखैर्वो अहं तव वीरं विधेय तव देवि सन्दृशि। ओम भूर्भुवस्वः विनायकीं पूजयामि। ओम द्वायामि ममनामन्दमानस्तदा शास्त्रीयमानो अब्रभिः अहीरमानो वरुणे हवोदिवसगुं समान आयुः प्रमुखैः तुलसी वरुणाय नमः पूजयामि। ओम पुष्पासनम् पद्मोऽस्मि समानानामुद्यतामि वसूर्जः इमन्दमवितिष्ठामि। ओम आगच्छाभिजासति आसनार्थी अच्युतान् समर्पयामि। ओम पादयोर्पाद।